तथा गुणातीतं गुरुं प्रीत्या मुमुक्षु स्वात्ममुक्तये काशजां द्विगुणां मालां कण्ठे सदैव धारये सत्सङ्गं हि समाश्रित्य सत्सङ्गनियमांस्तथा गुरुं ब्रह्मस्वरूपं तु विना न सम्भवेत् भवेत् तत्त्वतो ब्रह्मविद्यायां साक्षात्कारो हि जीवने प्रोत्तमो निर्विकल्पश्च निश्चयः परमात्मनः न स्वात्मब्रह्मभावोऽपि ब्रह्माक्षरं गुरुं विना नैवाग्नितत्त्वतो भक्तिं परमानन्दप्रापणं नापि त्रिविधतापानां नाशो ब्रह्म गुरुं विना अतः समाश्रये नित्यं प्रत्यक्षमक्षरं गुरुं सर्वसिद्धिकरं दिव्यं परमात्मानुभावकम् सर्वं दुर्व्यसनं त्याज्यं सर्वैः सत्सङ्गिनी सदा अनेकरोगदुःखानां कारणं व्यसनं यतः सुरागङ्गाधमालानि यद्यद्भवेत् मादकम् तद्भक्षयेत् पिबेन्नैव धूम्रपानमभित्यजेत् परित्याज्यं सदा द्यूतं सर्वैः सर्वप्रकारकम् त्यक्तव्यो व्यभिचारश्च नारीभिः पुरुषैस्तथा मांसं मत्स्यं तथाण्डानि भक्षयेयुर्न कर्हिचित् पलाण्डुं लशुनं हिन्दुरसत्सङ्गिनो जनाः पातव्यं गालितं पेयं जलं दुग्धादिकं तथा खाद्यं पानमशुद्धं यं गृह्णीयाद्वस्तु तन्नहि चौर्यं न कर्हिचित् कार्यं सत्सङ्गमाश्रिते जनैः धर्मार्थमपि नो कार्यं चोरकार्यं तु कर्हिचित् नैवान्यस्वामिकं ग्राह्यं तदनुज्ञां विना स्वयं पुष्पफलाद्यविवस्तु सूक्ष्मचौर्यं तदुच्यते मनुष्याणां पशूनां वा मत्कुणादैः सपक्षिणां केषाञ्चित् जीवजन्तूनां हिंसाकार्या न कर्हिचित् अहिंसा परमो धर्मो हिंसा स्वधर्मरूपिणी श्रुतिस्मृत्यादिशास्त्रेषु स्फुटमेवं प्रकीर्तितम् यागात्मप्यजादीनां निर्दोषाणां हि प्राणिनां हिंसनं नैव कर्तव्यं सत्सङ्गिभिः कदाचन यागादिके च कर्तव्ये सिद्धान्तं साम्प्रदायिकम् अनुसृत्य हि कर्तव्यं हिंसारहितमेव तत् मत्वापि यज्ञशेषं च वापि देवनिवेदितम् मांसं कदापि भक्ष्यं न सत्सङ्गमाश्रिते जनैः कस्यापि ताडनं नैव करणीयं कदाचन अपशब्दापमानादिसूक्ष्महिंसापि नैव च संसाकीर्तिधनद्रव्य स्त्रीपुरुषादिकाप्तये मानेशाक्रोधकस्यापि हिंसां नैव समाचरेत् मनसा वचसा वापि कर्मणा हिंसने कृते तस्थितो दुःख्यते नूनं स्वामिनारायणो हरिः आत्मघातोऽपि हिंसैव न कार्योऽथ कदाचन वचनकरबन्धादे द्विषभक्षादिभिस्तथा दुःखलज्जा भयक्रोधरोगाद्यापत्तिकारणात् धर्मार्थमपि कश्चिद्धिरन्यान्न स्वं न वा परम् तीर्थेऽपि नैव कर्तव्यमात्मघातो मुमुक्षुभिः नैवाविमोक्षपुण्याप्तिभावात् कार्यसतत्र च भगवान् सर्वकर्तासि दयालु सर्वरक्षकः स एव नाशकः सर्वसङ्कटानां सदा मम भगवान्